पूर्वभागे उत्तराग्राः पूर्वापवर्गाः तिस्रो रेखाः विलिखेत। ततो दक्षिणभागे पूर्वाग्राः उत्तरापवर्गाः तिस्रः, पश्चिमे उत्तराग्राः पूर्वापवर्गाः तिस्रः, उत्तरे पूर्वाग्राः उत्तरापवर्गाः तिस्रः रेखाः विलिखेत। एवं द्वादशरेखाः विलिख्य तन्मध्ये पूर्वाग्रे द्वे, उत्तराग्रे द्वे, आग्नेयाग्रे द्वे, ईशानाग्रे द्वे, एवम् अष्टौ रेखाश्च विलिखेत। आहत्य 20 रेखाः भवन्ति। तत्रैव मध्ये आग्नेयादिचतुर्षु विदिक्षु दक्षिणतः आरभ्य ईशानाग्रे द्वे, पुनः पश्चिमादारभ्य आग्नेयाग्रे द्वे, एवं पश्चिमादारभ्य ईशानाग्रे द्वे, एवम् उत्तरादारभ्य आग्नेयाग्रे द्वे इति अष्टौ रेखाश्च लिखेत। एवं कृते 28 रेखाः भवन्ति। बहिरष्टदिक्षु पृथक् पृथक् वृत्तत्रयं विलिखेत।